शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवरदं ध्यायेत् सर्वविघ्नोपशान्तये सूर्याय चंद्राय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहुवे केतवे नमः जपाकुसुमसंकाशं काशपेवं महाजितिं तमोरिं सर्वपापज्ञं प्रणतोऽस्मि दिवाकरम् दधिशङ्खत्रिशालाभिं शीलोदानं समुद्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं तरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्नं च मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण पतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम् देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तन्नमामि बृहस्पतिं हिमकुन्दमुरारावं दैत्यानां परमं गुरुं सर्वशास्त्रभवतारम्।